श्री सूर्यमंडल स्तोत्रम। नमोस्तु सूर्याय सहस्ररश्मये सहस्रशाखान्वित संभवात्मने सहस्र योगो भवभावभागिने सहस्र संकायुगधारिणे नमः। यन्मण्डलं दीप्तिकरं विशालं रत्नप्रभं तीव्रमनादिरूपं दारिद्र्यदुःखक्षयकारणं च पुनातु मां तस्य वितुर्वरेण्यं। यन्मण्डलं देवगणैः सुपूजितं विप्रः स्तुतं भवान् मुक्तिकोविदं तं देवदेवं प्रणमामि सूर्यं पुनातु मां तस्य वितुर्वरेण्यं। यन्मण्डलं ज्ञानघनं तगम्यं त्रैलोक्यपूज्यं त्रिगुणात्मरूपं समस्ततेजोमय दिव्यरूपं पुनातु मां तस्य वितुर्वरेण्यं। यन्मण्डलं गुणमतिप्रबोधं धर्मस्य वृद्धिं कुरुते जनानां यत्सर्वपापक्षयकारणं च पुनातु मां तस्य वितुर्वरेण्यं। यन्मण्डलं व्याधिविनाशदक्षं यद्यजुःसमासु सम्प्रगीतं प्रकाशितं येन च भूर्भुवस्सुः पुनातु मां तस्य वितुर्वरेण्यं। यन्मण्डलं वेदविदो वदन्ति गायन्ति यच्चारणसिद्धसङ्घा यद्योगिनो योगजुषां च सङ्गः पुनातु मां तस्य वितुर्वरेण्यं। यन्मण्डलं सर्वजनस्य पूजितं ज्योतिष्य कुर्यादिह मृत्यलोके यत्कालकालाद्यमनादिरूपं पुनातु मां तस्य वितुर्वरेण्यं। यन्मण्डलं विष्णुचतुर्मुखाख्यं यदक्षरं पापहरं जनानां यत्कालकल्पक्षयकारणं च पुनातु मां तस्य वितुर्वरेण्यं। यन्मण्डलं विश्वसृजं प्रसिद्ध मुत्पत्तिरक्षा प्रलयप्रगल्भं यस्मिन् जगत्संहृतेऽखिलं च पुनातु मां तस्य वितुर्वरेण्यं। यन्मण्डलं सर्वगतस्य विष्णु रात्मा परं धाम विशुद्धतत्त्वं सुष्मान्तरयोगपथानुगम्यं पुनातु मां तस्य वितुर्वरेण्यं। यन्मण्डलं वेदविदोपगीतं यद्योगिनां योगपथानुगम्यं तत्सर्ववेद्यं प्रणमामि सूर्यं पुनातु मां तस्य वितुर्वरेण्यं। सूर्यमण्डलस्विस्तोत्रं यः पठेत् सततं नरः सर्वपापविशुद्धात्मा सूर्यलोके महीयते। नमोस्तु सूर्याय सहस्ररश्मये सहस्रशाखान्वित संभवात्मने सहस्रयोगो भवभावभागिने सहस्रसंकायुगधारिणे नमः। यन्मण्डलं दीप्तिकरं विशालं रत्नप्रभं तीव्रमनादिरूपं दारिद्र्यदुःखक्षयकारणं च पुनातु मां तस्य वितुर्वरेण्यं। यन्मण्डलं देवगणैः सुपूजितं विप्रः स्तुतं भवान् मुक्तिकोविदं तं देवदेवं प्रणमामि सूर्यं पुनातु मां तस्य वितुर्वरेण्यं। यन्मण्डलं ज्ञानघनं तगम्यं त्रैलोक्यपूज्यं त्रिगुणात्मरूपं समस्ततेजोमय दिव्यरूपं पुनातु मां तस्य वितुर्वरेण्यं। यन्मण्डलं गुणमतिप्रबोधं धर्मस्य वृद्धिं कुरुते जनानां यत्सर्वपापक्षयकारणं च पुनातु मां तस्य वितुर्वरेण्यं। यन्मण्डलं व्याधिविनाशदक्षं यद्यजुःसमासु सम्प्रगीतं प्रकाशितं येन च भूर्भुवस्सुः पुनातु मां तस्य वितुर्वरेण्यं। यन्मण्डलं वेदविदो वदन्ति गायन्ति यच्चारणसिद्धसङ्घा यद्योगिनो योगजुषां च सङ्गः पुनातु मां तस्य वितुर्वरेण्यं। यन्मण्डलं सर्वजनस्य पूजितं ज्योतिष्य कुर्यादिह मृत्यलोके यत्कालकालाद्यमनादिरूपं पुनातु मां तस्य वितुर्वरेण्यं। यन्मण्डलं विष्णुचतुर्मुखाख्यं यदक्षरं पापहरं जनानां यत्कालकल्पक्षयकारणं च पुनातु मां तस्य वितुर्वरेण्यं। यन्मण्डलं विश्वसृजं प्रसिद्ध मुत्पत्तिरक्षा प्रलयप्रगल्भं यस्मिन् जगत्संहृतेऽखिलं च पुनातु मां तस्य वितुर्वरेण्यं। यन्मण्डलं सर्वगतस्य विष्णु रात्मा परं धाम विशुद्धतत्त्वं सुष्मान्तरयोगपथानुगम्यं पुनातु मां तस्य वितुर्वरेण्यं। यन्मण्डलं वेदविदोपगीतं यद्योगिनां योगपथानुगम्यं तत्सर्ववेद्यं प्रणमामि सूर्यं पुनातु मां तस्य वितुर्वरेण्यं। सूर्यमण्डलस्विस्तोत्रं यः पठेत् सततं नरः सर्वपापविशुद्धात्मा सूर्यलोके महीयते। नमोस्तु सूर्याय सहस्ररश्मये सहस्रशाखान्वित संभवात्मने सहस्रयोगो भवभावभागिने सहस्रसंकायुगधारिणे नमः। यन्मण्डलं दीप्तिकरं विशालं रत्नप्रभं तीव्रमनादिरूपं
दारिद्र्यदुःखक्षयकारणं च पुनातु मां तस्य वितुर्वरेण्यं यन्मण्डलं देवगणः सुपूजितं विप्रः स्तुतं भवान् मुक्तिकोविदं तं देवदेवं प्रणमामि सूर्यं पुनातु मां तस्य वितुर्वरेण्यं यन्मण्डलं ज्ञानघनं तगम्यं त्रैलोक्यपूज्यं त्रिगुणात्मरूपं समस्ततेजोमय दिव्यरूपं पुनातु मां तस्य वितुर्वरेण्यं यन्मण्डलं गुणमतिप्रबोधं धर्मस्य वृद्धिं कुरुते जनानां यत्सर्वपापक्षयकारणं च पुनातु मां तस्य वितुर्वरेण्यं यन्मण्डलं व्याधिविनाशदक्षं यज्जजुः समासु सम्प्रगीतं प्रकाशितं येन च भूर्भुवस्सुः पुनातु मां तस्य वितुर्वरेण्यं यन्मण्डलं वेदविदो वदन्ति गायन्ति यच्चारणसिद्धसङ्घा यद्योगिनो योगजुषां च सङ्गः पुनातु मां तस्य वितुर्वरेण्यं यन्मण्डलं सर्वजनस्य पूजितं ज्योतिष्य कुर्यादिहमृत्यलोके यत्कालकालाद्यमनादिरूपं पुनातु मां तस्य वितुर्वरेण्यं यन्मण्डलं विष्णुचतुर्मुखाख्यं यदक्षरं पापहरं जनानां यत्कालकल्पक्षयकारणं च पुनातु मां तस्य वितुर्वरेण्यं यन्मण्डलं विश्वसृजं प्रसिद्धमुत्पत्तिरक्षा प्रलयप्रगल्भं यस्मिन् जगत्संहृतेऽखिलं च पुनातु मां तस्य वितुर्वरेण्यं यन्मण्डलं सर्वगतस्य विष्णुरात्मा परं धाम विशुद्धतत्त्वं सुष्मान्तरयोगपथानुगम्यं पुनातु मां तस्य वितुर्वरेण्यं यन्मण्डलं वेदविदोपगीतं यद्योगिनां योगपथानुगम्यं तत्सर्ववेद्यं प्रणमामि सूर्यं पुनातु मां तस्य वितुर्वरेण्यं सूर्यमण्डलस्विस्तोत्रं यः पठेत् सततं नरः सर्वपापविशुद्धात्मा सूर्यलोके महीयते नमोऽस्तु सूर्याय सहस्ररश्मये सहस्रशाखान्वितसम्भवात्मने सहस्रयोगो भवभावभागिने सहस्रशङ्कायुगधारिणे नमः यन्मण्डलं दीप्तिकरं विशालं रत्नप्रभं तीव्रमनादिरूपं दारिद्र्यदुःखक्षयकारणं च पुनातु मां तस्य वितुर्वरेण्यं यन्मण्डलं देवगणः सुपूजितं विप्रः स्तुतं भवान् मुक्तिकोविदं तं देवदेवं प्रणमामि सूर्यं पुनातु मां तस्य वितुर्वरेण्यं यन्मण्डलं ज्ञानघनं तगम्यं त्रैलोक्यपूज्यं त्रिगुणात्मरूपं समस्ततेजोमय दिव्यरूपं पुनातु मां तस्य वितुर्वरेण्यं यन्मण्डलं गुणमतिप्रबोधं धर्मस्य वृद्धिं कुरुते जनानां यत्सर्वपापक्षयकारणं च पुनातु मां तस्य वितुर्वरेण्यं यन्मण्डलं व्याधिविनाशदक्षं यज्जजुः समासु सम्प्रगीतं प्रकाशितं येन च भूर्भुवस्सुः पुनातु मां तस्य वितुर्वरेण्यं यन्मण्डलं वेदविदो वदन्ति गायन्ति यच्चारणसिद्धसङ्घा यद्योगिनो योगजुषां च सङ्गः पुनातु मां तस्य वितुर्वरेण्यं यन्मण्डलं सर्वजनस्य पूजितं ज्योतिष्य कुर्यादिहमृत्यलोके यत्कालकालाद्यमनादिरूपं पुनातु मां तस्य वितुर्वरेण्यं यन्मण्डलं विष्णुचतुर्मुखाख्यं यदक्षरं पापहरं जनानां यत्कालकल्पक्षयकारणं च पुनातु मां तस्य वितुर्वरेण्यं यन्मण्डलं विश्वसृजं प्रसिद्धमुत्पत्तिरक्षा प्रलयप्रगल्भं यस्मिन् जगत्संहृतेऽखिलं च पुनातु मां तस्य वितुर्वरेण्यं यन्मण्डलं सर्वगतस्य विष्णुरात्मा परं धाम विशुद्धतत्त्वं सुष्मान्तरयोगपथानुगम्यं पुनातु मां तस्य वितुर्वरेण्यं यन्मण्डलं वेदविदोपगीतं यद्योगिनां योगपथानुगम्यं तत्सर्ववेद्यं प्रणमामि सूर्यं पुनातु मां तस्य वितुर्वरेण्यं सूर्यमण्डलस्विस्तोत्रं यः पठेत् सततं नरः सर्वपापविशुद्धात्मा सूर्यलोके महीयते नमोऽस्तु सूर्याय सहस्ररश्मये सहस्रशाखान्वितसम्भवात्मने सहस्रयोगो भवभावभागिने सहस्रशङ्कायुगधारिणे नमः यन्मण्डलं दीप्तिकरं विशालं रत्नप्रभं तीव्रमनादिरूपं दारिद्र्यदुःखक्षयकारणं च पुनातु मां तस्य वितुर्वरेण्यं यन्मण्डलं देवगणः सुपूजितं विप्रः स्तुतं भवान् मुक्तिकोविदं तं देवदेवं प्रणमामि सूर्यं पुनातु मां तस्य वितुर्वरेण्यं यन्मण्डलं ज्ञानघनं तगम्यं
त्रैलोक्यपूज्यं त्रिगुणात्मरूपं समस्ततेजोमय दिव्यरूपं पुनातु मां तस्य वितुर्वरेण्यं यन्मण्डलं गुणमतिप्रबोधं धर्मस्य वृद्धिं कुरुते जनानां यत्सर्वपापक्षयकारणं च पुनातु मां तस्य वितुर्वरेण्यं यन्मण्डलं व्याधिविनाशदक्ष्यं यज्जजुः समासु सम्प्रगीतं प्रकाशितं येन च भूर्भुवस्सुः पुनातु मां तस्य वितुर्वरेण्यं यन्मण्डलं वेदविदो वदन्ति गायन्ति यच्चारणसिद्धसङ्घा यज्योगिनो योगजुषां च सङ्गः पुनातु मां तस्य वितुर्वरेण्यं यन्मण्डलं सर्वजनस्य पूजितं ज्योतिष्य कुर्यादिहमृत्यलोके यत्कालकालाद्यमनादिरूपं पुनातु मां तस्य वितुर्वरेण्यं यन्मण्डलं विष्णुचतुर्मुखाख्यं यदक्षरं पापहरं जनानां यत्कालकल्पक्षयकारणं च पुनातु मां तस्य वितुर्वरेण्यं यन्मण्डलं विश्वसृजं प्रसीद मुत्पत्तिरक्षा प्रलयप्रगल्भं यस्मिन् जगत्संहृतेऽखिलं च पुनातु मां तस्य वितुर्वरेण्यं यन्मण्डलं सर्वगतस्य विष्णुरात्मा परं धाम विशुद्धतत्त्वं सुष्मान्तरयोगपथानुगम्यं पुनातु मां तस्य वितुर्वरेण्यं यन्मण्डलं वेदविदोपगीतं यज्योगिनां योगपथानुगम्यं तत्सर्ववेद्यं प्रणमामि सूर्यं पुनातु मां तस्य वितुर्वरेण्यं सूर्यमण्डलस्विस्तोत्रं यः पठेत् सततं नरः सर्वपापविशुद्धात्मा सूर्यलोके महीयते नमोऽस्तु सूर्याय सहस्ररश्मये सहस्रशाखान्वितसम्भवात्मने सहस्रयोगो भवभावभागिने सहस्रशङ्कायुगधारिणे नमः यन्मण्डलं दीप्तिकरं विशालं रत्नप्रभं तीव्रमनादिरूपं दारिद्र्यदुःखक्षयकारणं च पुनातु मां तस्य वितुर्वरेण्यं यन्मण्डलं देवगणः सुपूजितं विप्रः स्तुतं भवान् मुक्तिकोविदं तं देवदेवं प्रणमामि सूर्यं पुनातु मां तस्य वितुर्वरेण्यं यन्मण्डलं ज्ञानघनं तगम्यं त्रैलोक्यपूज्यं त्रिगुणात्मरूपं समस्ततेजोमय दिव्यरूपं पुनातु मां तस्य वितुर्वरेण्यं यन्मण्डलं गुणमतिप्रबोधं धर्मस्य वृद्धिं कुरुते जनानां यत्सर्वपापक्षयकारणं च पुनातु मां तस्य वितुर्वरेण्यं यन्मण्डलं व्याधिविनाशदक्ष्यं यज्जजुः समासु सम्प्रगीतं प्रकाशितं येन च भूर्भुवस्सुः पुनातु मां तस्य वितुर्वरेण्यं यन्मण्डलं वेदविदो वदन्ति गायन्ति यच्चारणसिद्धसङ्घा यज्योगिनो योगजुषां च सङ्गः पुनातु मां तस्य वितुर्वरेण्यं यन्मण्डलं सर्वजनस्य पूजितं ज्योतिष्य कुर्यादिहमृत्यलोके यत्कालकालाद्यमनादिरूपं पुनातु मां तस्य वितुर्वरेण्यं यन्मण्डलं विष्णुचतुर्मुखाख्यं यदक्षरं पापहरं जनानां यत्कालकल्पक्षयकारणं च पुनातु मां तस्य वितुर्वरेण्यं यन्मण्डलं विश्वसृजं प्रसीद मुत्पत्तिरक्षा प्रलयप्रगल्भं यस्मिन् जगत्संहृतेऽखिलं च पुनातु मां तस्य वितुर्वरेण्यं यन्मण्डलं सर्वगतस्य विष्णुरात्मा परं धाम विशुद्धतत्त्वं सुष्मान्तरयोगपथानुगम्यं पुनातु मां तस्य वितुर्वरेण्यं यन्मण्डलं वेदविदोपगीतं यज्योगिनां योगपथानुगम्यं तत्सर्ववेद्यं प्रणमामि सूर्यं पुनातु मां तस्य वितुर्वरेण्यं सूर्यमण्डलस्विस्तोत्रं यः पठेत् सततं नरः सर्वपापविशुद्धात्मा सूर्यलोके महीयते नमोऽस्तु सूर्याय सहस्ररश्मये सहस्रशाखान्वितसम्भवात्मने सहस्रयोगो भवभावभागिने सहस्रशङ्कायुगधारिणे नमः यन्मण्डलं दीप्तिकरं विशालं रत्नप्रभं तीव्रमनादिरूपं दारिद्र्यदुःखक्षयकारणं च पुनातु मां तस्य वितुर्वरेण्यं यन्मण्डलं देवगणः सुपूजितं विप्रः स्तुतं भवान् मुक्तिकोविदं तं देवदेवं प्रणमामि सूर्यं पुनातु मां तस्य वितुर्वरेण्यं यन्मण्डलं ज्ञानघनं तगम्यं त्रैलोक्यपूज्यं त्रिगुणात्मरूपं समस्ततेजोमय दिव्यरूपं पुनातु मां तस्य वितुर्वरेण्यं यन्मण्डलं गुणमतिप्रबोधं धर्मस्य वृद्धिं कुरुते जनानां यत्सर्वपापक्षयकारणं च पुनातु मां तस्य वितुर्वरेण्यं
यन्मण्डलं व्याधिविनाशदक्ष्यं यज्जजुः समासु सम्प्रगीतं प्रकाशितं येन च भूर्भुवस्सुः पुनातु मां तस्य वितुर्वरेण्यं यन्मण्डलं वेदविदो वदन्ति गायन्ति यच्चारणसिद्धसङ्घा यज्योगिनो योगजुषां च सङ्गः पुनातु मां तस्य वितुर्वरेण्यं यन्मण्डलं सर्वजनस्य पूजितं ज्योतिष्य कुर्यादिह मृत्यलोके यत्कालकालाद्यमनादिरूपं पुनातु मां तस्य वितुर्वरेण्यं यन्मण्डलं विष्णुचतुर्मुखाख्यं यदक्षरं पापहरं जनानां यत्कालकल्पक्षयकारणं च पुनातु मां तस्य वितुर्वरेण्यं यन्मण्डलं विश्वसृजं प्रसीद मुत्पत्तिरक्षा प्रलयप्रगल्भं यस्मिन् जगत्संहृतेऽखिलं च पुनातु मां तस्य वितुर्वरेण्यं यन्मण्डलं सर्वगतस्य विष्णुरात्मा परं धाम विशुद्धतत्त्वं सुष्मान्तरयोगपथानुगम्यं पुनातु मां तस्य वितुर्वरेण्यं यन्मण्डलं वेदविदोपगीतं यज्योगिनां योगपथानुगम्यं तत्सर्ववेद्यं प्रणमामि सूर्यं पुनातु मां तस्य वितुर्वरेण्यं सूर्यमण्डलस्विस्तोत्रं यः पठेत् सततं नरः सर्वपापविशुद्धात्मा सूर्यलोके महीयते नमोऽस्तु सूर्याय सहस्ररश्मये सहस्रशाखान्वितसम्भवात्मने सहस्रयोगो भवभावभागिने सहस्रशङ्कायुगधारिणे नमः यन्मण्डलं दीप्तिकरं विशालं रत्नप्रभं तीव्रमनादिरूपं दारिद्र्यदुःखक्षयकारणं च पुनातु मां तस्य वितुर्वरेण्यं यन्मण्डलं देवगणः सुपूजितं विप्रः स्तुतं भवान् मुक्तिकोविदं तं देवदेवं प्रणमामि सूर्यं पुनातु मां तस्य वितुर्वरेण्यं यन्मण्डलं ज्ञानघनं तगम्यं त्रैलोक्यपूज्यं त्रिगुणात्मरूपं समस्ततेजोमय दिव्यरूपं पुनातु मां तस्य वितुर्वरेण्यं यन्मण्डलं गुणमतिप्रबोधं धर्मस्य वृद्धिं कुरुते जनानां यत्सर्वपापक्षयकारणं च पुनातु मां तस्य वितुर्वरेण्यं यन्मण्डलं व्याधिविनाशदक्ष्यं यज्जजुः समासु सम्प्रगीतं प्रकाशितं येन च भूर्भुवस्सुः पुनातु मां तस्य वितुर्वरेण्यं यन्मण्डलं वेदविदो वदन्ति गायन्ति यच्चारणसिद्धसङ्घा यज्योगिनो योगजुषां च सङ्गः पुनातु मां तस्य वितुर्वरेण्यं यन्मण्डलं सर्वजनस्य पूजितं ज्योतिष्य कुर्यादिह मृत्यलोके यत्कालकालाद्यमनादिरूपं पुनातु मां तस्य वितुर्वरेण्यं यन्मण्डलं विष्णुचतुर्मुखाख्यं यदक्षरं पापहरं जनानां यत्कालकल्पक्षयकारणं च पुनातु मां तस्य वितुर्वरेण्यं यन्मण्डलं विश्वसृजं प्रसीद मुत्पत्तिरक्षा प्रलयप्रगल्भं यस्मिन् जगत्संहृतेऽखिलं च पुनातु मां तस्य वितुर्वरेण्यं यन्मण्डलं सर्वगतस्य विष्णुरात्मा परं धाम विशुद्धतत्त्वं सुष्मान्तरयोगपथानुगम्यं पुनातु मां तस्य वितुर्वरेण्यं यन्मण्डलं वेदविदोपगीतं यज्योगिनां योगपथानुगम्यं तत्सर्ववेद्यं प्रणमामि सूर्यं पुनातु मां तस्य वितुर्वरेण्यं सूर्यमण्डलस्विस्तोत्रं यः पठेत् सततं नरः सर्वपापविशुद्धात्मा सूर्यलोके महीयते नमोऽस्तु सूर्याय सहस्ररश्मये सहस्रशाखान्वितसम्भवात्मने सहस्रयोगो भवभावभागिने सहस्रशङ्कायुगधारिणे नमः यन्मण्डलं दीप्तिकरं विशालं रत्नप्रभं तीव्रमनादिरूपं दारिद्र्यदुःखक्षयकारणं च पुनातु मां तस्य वितुर्वरेण्यं यन्मण्डलं देवगणः सुपूजितं विप्रः स्तुतं भवान् मुक्तिकोविदं तं देवदेवं प्रणमामि सूर्यं पुनातु मां तस्य वितुर्वरेण्यं यन्मण्डलं ज्ञानघनं तगम्यं त्रैलोक्यपूज्यं त्रिगुणात्मरूपं समस्ततेजोमय दिव्यरूपं पुनातु मां तस्य वितुर्वरेण्यं यन्मण्डलं गुणमतिप्रबोधं धर्मस्य वृद्धिं कुरुते जनानां यत्सर्वपापक्षयकारणं च पुनातु मां तस्य वितुर्वरेण्यं यन्मण्डलं व्याधिविनाशदक्ष्यं यज्जजुः समासु सम्प्रगीतं प्रकाशितं येन च भूर्भुवस्सुः पुनातु मां तस्य वितुर्वरेण्यं यन्मण्डलं वेदविदो वदन्ति गायन्ति यच्चारणसिद्धसङ्घा यज्योगिनो योगजुषां च सङ्गः
पुनातु मां तस्य वितुर्वरेण्यं यन्मण्डलं सर्वजनस्य पूजितं ज्योतिष्य कुर्यादिह मृत्यलोके यत्कालकालाद्यमनादिरूपं पुनातु मां तस्य वितुर्वरेण्यं यन्मण्डलं विष्णुचतुर्मुखाख्यं यदक्षरं पापहरं जनानां यत्कालकल्पक्षयकारणं च पुनातु मां तस्य वितुर्वरेण्यं यन्मण्डलं विश्वसृजं प्रसीद मुत्पत्ति रक्षा प्रलय प्रगल्भं यस्मिन् जगत् संहृतेऽखिलं च पुनातु मां तस्य वितुर्वरेण्यं यन्मण्डलं सर्वगतस्य विष्णु रात्मा परं धाम विशुद्धतत्त्वं सुष्मान्तरयोगपथानुगम्यं पुनातु मां तस्य वितुर्वरेण्यं यन्मण्डलं वेदविदोपगीतं यद्योगिनां योगपथानुगम्यं तत्सर्ववेद्यं प्रणमामि सूर्यं पुनातु मां तस्य वितुर्वरेण्यं सूर्यमण्डलस्विस्तोत्रं यः पठेत् सततं नरः सर्वपापविशुद्धात्मा सूर्यलोके महीयते। नमोऽस्तु सूर्याय सहस्ररश्मये सहस्रशाकान्वितसम्भवात्मने सहस्रयोगो भवभावभागिने सहस्रशङ्कायुगधारिणे नमः। यन्मण्डलं दीप्तिकरं विशालं रत्नप्रभं तीव्रमनादिरूपं दारिद्र्यदुःखक्षयकारणं च पुनातु मां तस्य वितुर्वरेण्यं यन्मण्डलं देवगणः सुपूजितं विप्रः स्तुतं भवान् मुक्तिकोविदं तं देवदेवं प्रणमामि सूर्यं पुनातु मां तस्य वितुर्वरेण्यं यन्मण्डलं ज्ञानघनं तगम्यं त्रैलोक्यपूज्यं त्रिगुणात्मरूपं समस्ततेजोमय दिव्यरूपं पुनातु मां तस्य वितुर्वरेण्यं यन्मण्डलं गुणमतिप्रबोधं धर्मस्य वृद्धिं कुरुते जनानां यत्सर्वपापक्षयकारणं च पुनातु मां तस्य वितुर्वरेण्यं यन्मण्डलं व्याधिविनाशदक्षं यद्यजुःसमासु सम्प्रगीतं प्रकाशितं येन च भूर्भुवस्सुः पुनातु मां तस्य वितुर्वरेण्यं यन्मण्डलं वेदविदो वदन्ति गायन्ति यच्चारणसिद्धसङ्घा यद्योगिनो योगजुषां च सङ्गः पुनातु मां तस्य वितुर्वरेण्यं यन्मण्डलं सर्वजनस्य पूजितं ज्योतिष्य कुर्यादिह मृत्यलोके यत्कालकालाद्यमनादिरूपं पुनातु मां तस्य वितुर्वरेण्यं यन्मण्डलं विष्णुचतुर्मुखाख्यं यदक्षरं पापहरं जनानां यत्कालकल्पक्षयकारणं च पुनातु मां तस्य वितुर्वरेण्यं यन्मण्डलं विश्वसृजं प्रसीद मुत्पत्ति रक्षा प्रलय प्रगल्भं यस्मिन् जगत् संहृतेऽखिलं च पुनातु मां तस्य वितुर्वरेण्यं यन्मण्डलं सर्वगतस्य विष्णु रात्मा परं धाम विशुद्धतत्त्वं सुष्मान्तरयोगपथानुगम्यं पुनातु मां तस्य वितुर्वरेण्यं यन्मण्डलं वेदविदोपगीतं यद्योगिनां योगपथानुगम्यं तत्सर्ववेद्यं प्रणमामि सूर्यं पुनातु मां तस्य वितुर्वरेण्यं सूर्यमण्डलस्विस्तोत्रं यः पठेत् सततं नरः सर्वपापविशुद्धात्मा सूर्यलोके महीयते। नमोऽस्तु सूर्याय सहस्ररश्मये सहस्रशाकान्वितसम्भवात्मने सहस्रयोगो भवभावभागिने सहस्रशङ्कायुगधारिणे नमः। यन्मण्डलं दीप्तिकरं विशालं रत्नप्रभं तीव्रमनादिरूपं दारिद्र्यदुःखक्षयकारणं च पुनातु मां तस्य वितुर्वरेण्यं यन्मण्डलं देवगणः सुपूजितं विप्रः स्तुतं भवान् मुक्तिकोविदं तं देवदेवं प्रणमामि सूर्यं पुनातु मां तस्य वितुर्वरेण्यं यन्मण्डलं ज्ञानघनं तगम्यं त्रैलोक्यपूज्यं त्रिगुणात्मरूपं समस्ततेजोमय दिव्यरूपं पुनातु मां तस्य वितुर्वरेण्यं यन्मण्डलं गुणमतिप्रबोधं धर्मस्य वृद्धिं कुरुते जनानां यत्सर्वपापक्षयकारणं च पुनातु मां तस्य वितुर्वरेण्यं यन्मण्डलं व्याधिविनाशदक्षं यद्यजुःसमासु सम्प्रगीतं प्रकाशितं येन च भूर्भुवस्सुः पुनातु मां तस्य वितुर्वरेण्यं यन्मण्डलं वेदविदो वदन्ति गायन्ति यच्चारणसिद्धसङ्घा यद्योगिनो योगजुषां च सङ्गः पुनातु मां तस्य वितुर्वरेण्यं यन्मण्डलं सर्वजनस्य पूजितं ज्योतिष्य कुर्यादिह मृत्यलोके यत्कालकालाद्यमनादिरूपं पुनातु मां तस्य वितुर्वरेण्यं यन्मण्डलं विष्णुचतुर्मुखाख्यं यदक्षरं पापहरं जनानां
यत्कालकल्पक्षयकारणं च पुनातु मां तस्य वितुर्वरेण्यं यन्मण्डलं विश्वसृजं प्रसीद मुत्पत्तिरक्षा प्रलयप्रगल्भं यस्मिन् जगत्संहृतेऽखिलं च पुनातु मां तस्य वितुर्वरेण्यं यन्मण्डलं सर्वगतस्य विष्णुरात्मा परं धाम विशुद्धतत्त्वं सुष्मान्तरयोगपथानुगम्यं पुनातु मां तस्य वितुर्वरेण्यं यन्मण्डलं वेदविदोपगीतं यद्योगिनां योगपथानुगम्यं तत्सर्ववेद्यं प्रणमामि सूर्यं पुनातु मां तस्य वितुर्वरेण्यं सूर्यमण्डलस्विस्तोत्रं यः पठेत् सततं नरः सर्वपापविशुद्धात्मा सूर्यलोके महीयते। इति श्री भविष्योत्तरपुराणे श्रीकृष्ण अर्जुन संवादे श्री सूर्यमण्डलस्तोत्रं सम्पूर्णम्। ओम सूर्यदेवाय नमः।